अथ 15 सर्गः। ते तु ताम् रजनीमुष्य ब्राह्मणा वेदपारगाः उपतस्थुरुपस्थानम् सह राजपुरोहिताः अमात्याबलमुख्याश्च मुख्या ये निगमस्य च राघवस्याभिषेकार्थे प्रीयमाणाः सुसङ्गताः उदिते विमले सूर्ये पुष्ये चाभ्यागते हनि लग्ने कर्कटके प्राप्ते जन्म रामस्य च स्थिते अभिषेकाय रामस्य द्विजेन्द्रैरुपकल्पितम् काञ्चनाजलकुम्भाश्च भद्रपीठम् स्वलङ्कृतम् रथश्च सम्यगास्तीर्णो भास्वता व्याघ्रचर्मणा गङ्गायमुनयोः पुण्यात् सङ्गमादाहृतम् जलम् याश्चान्याः सरितः पुण्याः ह्रदाः कूपाः सरांसि च प्राग्वहाश्चोर्ध्ववाहाश्च तिर्यग्वाहाश्च क्षीरिणः ताभ्यश्चैवाहृतम् तोयम् समुद्रेभ्यश्च सर्वशः क्षौद्रम् दधिघृतम् लाजा दर्भाः सुमनसः पयः अष्टौ च कन्या रुचिरा मत्तश्च वरवारिणः सजलाः क्षीरिभिश्चन्ना घटाः काञ्चन राजताः पद्मोत्पलयुता भान्ति पूर्णाः परमवारिणा चन्द्रांशविकचप्रख्यम् पाण्डुरम् रत्नभूषितम् सज्जम् तिष्ठति रामस्य वालव्यजनमुत्तमम् चन्द्रमण्डलसङ्काशमातपत्रम् च पाण्डुरम् सज्जम् द्युतिकरम् श्रीमदभिषेकपुरःसरम् पाण्डुरश्च वृषः सज्जः पाण्डुराश्वश्च संस्थितः वादित्राणि च सर्वाणि वन्दिनश्च तथा परे इक्ष्वाकूणान्यथा राज्ये सम्भ्रियेताभिषेचनम् तथा जातीयमादाय राजपुत्राभिषेचनम् ते राजवचनात्तत्र समवेता महीपतिम् अपश्यन्तो ब्रुवन् को नु राज्ञो नः प्रतिवेदयेत् न पश्यामश्च राजानमुदितश्च दिवाकरः यौवराज्याभिषेकश्च सज्जो रामस्य धीमतः इति तेषु ब्रुवाणेषु सर्वांस्तांश्च महीपतीन् अब्रवीत्तानिदम् वाक्यम् सुमन्त्रो राजसत्कृतः रामम् राज्ञो नियोगेन त्वरया प्रस्थितो ह्यहम् पूज्या राज्ञो भवन्तश्च रामस्य तु विशेषतः अयम् पृच्छामि वचनात् सुखमायुष्मतामहम् राज्ञः सम्प्रति बुद्धस्य चानागमनकारणम् इत्युक्त्वान्तः पुरद्वारमाजगामपुराणवित् सदासक्तम् च तद्वेश्म सुमन्त्रः प्रविवेशः तुष्टावास्य तदा वंशम् प्रविश्य स विशाम्पतेः शयनीयम् नरेन्द्रस्य तदा साध्यव्यतिष्ठत सोऽत्यासाद्यतु तद्वेश्म तिरस्करणिमन्तरा आशीर्भिर्गुणयुक्ताभिरभितुष्टावराघवम् सोमसूर्यौ च काकुत्स्थ शिववैश्रवणावपि वरुणश्चाग्निरिन्द्रश्च विजयम् प्रदिशन्तु ते गता भगवती रात्रिरहः शिवमुपस्थितम् बुद्ध्यस्वराजशार्दूल कुरु कार्यमनन्तरम् ब्राह्मणा बलमुख्याश्च नैगमाश्चागतास्त्विह दर्शनम् तेऽभिकाङ्क्षन्ते प्रतिबुध्यस्व राघव स्तुवन्तम् तम् तदा सूतम् सुमन्त्रम् मन्त्रकोविदम् प्रतिबुध्य ततो राजा इदम् वचनमब्रवीत् राममानय सूतेति यदस्यभिहितो मया किमिदम् कारणम् येन ममाज्ञा प्रतिबाह्यते न चैव सम्प्रसुप्तोऽहमानयेहाशु राघवम् इति राजा दशरथः सूतम् तन्त्रान्वशात् पुनः स राजवचनम् श्रुत्वा शिरसा प्रतिपूज्यतम् निर्जगाम नृपावासान्मन्यमानः प्रियम् महत् प्रपन्नो राजमार्गम् च पताकाध्वजशोभितम् हृष्टः प्रमुदितः सूतो जगामाशु विलोकयन् ससूतस्तत्र शुश्राव रामाधिकरणाः कथाः अभिषेचन संयुक्ताः सर्वलोकस्य हृष्टवत् ततो ददर्श रुचिरम् कैलाससदृशप्रभम् रामवेश्म सुमन्त्रस्तु शक्रवेश्म समप्रभम् महाकपाटपिहितम् वितर्दिशतशोभितम् काञ्चन प्रतिमैकाग्रम् मणिविद्रुमतोरणम् शारदाभ्रगणप्रख्यम् दीप्तम् मेरुगुहासमम्
मणिभिर्वरमाल्यानाम् सुमहद्भिरलङ्कृतम् मुक्तामणिभिराकीर्णम् चन्दनागुरुभूषितम् गन्धान्मनोज्ञान् विसृजद्दार्दुरम् शिखरम् यथा सारसैश्च मयूरैश्च विनदद्भिर्विराजितम् सुकृतेः मृगाकीर्णमुत्कीर्णम् भक्तिभिस्तथा मनश्चक्षुश्च भूतानामाददत्तिग्मतेजसा चन्द्रभास्करसङ्काशम् कुबेरभवनोपमम् महेन्द्रधामप्रतिमम् नानापक्षिसमाकुलम् मेरुशृङ्गसमम् सूतो रामवेश्मददर्शः उपस्थितैः समाकीर्णम् जनैरञ्जलिकारिभिः उपादाय समाक्रान्तैस्तदा जानपदैर्जनैः रामाभिषेकसुमुखैरुन्मुखैः समलङ्कृतम् महामेघसमप्रख्यमुदग्रम् सुविराजितम् नानारत्नसमाकीर्णम् कुब्जकैरपि चावृतम् सवाजियुक्तेन रथेन सारथिः समाकुलम् राजकुलम् विराजयन् वरोथिना राजगृहाभिपातिना पुरस्य सर्वस्य मनांसि हर्षयन् ततः समासाद्य महाधनम् महत्प्रहृष्टरोमास बभूव सारथिः मृगैर्मयूरैश्च समाकुलोल्बणम् गृहम् वरार्हस्य शचीपतेरिव स तत्र कैलासनिभास्वलङ्कृताः प्रविश्य कक्ष्यास्त्रिदशालयोपमाः प्रियान् वरान् राममते स्थितान् बहून् व्यपोह्य शुद्धान्तमुपस्थितौ रथी स तत्र शुश्राव च हर्षयुक्ता रामाभिषेकार्थकृताम् जनानाम् नरेन्द्रसूनोरभिमङ्गलार्थाः सर्वस्य लोकस्य गिरः प्रहृष्टाः महेन्द्रसद्मप्रतिमम् च वेश्वरामस्य रम्यम् मृगपक्षिजुष्टम् ददर्श मेरोरिव शृङ्गमुच्चम् बिभ्राजमानम् प्रभया सुमन्त्रः उपस्थितैरञ्जलिकारिभिश्च सोपायनैर्जानपदैर्जनैश्च कोट्यापरार्धैश्च विमुक्तयानैः समाकुलम् द्वारपदम् ददर्श ततो महामेघमहीधराभम् प्रभिन्नमत्यङ्कुशमत्यसह्यम् रामोपवाह्यम् रुचिरम् ददर्श शत्रुञ्जयम् नागमुदग्रकायम् स्वलङ्कृतान् साश्वरथान् सकुञ्जरानमात्यमुख्यांश्च ददर्श वल्लभान् व्यपोह्य सूतः सहितान् समन्ततः समृद्धमन्तः पुरमाविवेशः ततोद्रिकूटाचलमेघसन्निभम् महाविमानोपमवेश्मसंयुतम् अवार्यमाणः प्रविवेश सारथिः प्रभूतरत्नम् मकरो यथार्णवम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 15 सर्गः।